ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टानेमिः स्वस्ति नो केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे अस्थौ प्रक्षाल्य पवित्रः पवित्रो वा परमावस्थाङ्गतो गुणार्यः स्मरेत् पुण्डरी सवाह्य मन्त्रस्वती पुण्डरी काष्ठपुनातो पुण्डरी ओम प्रणवस्य परब्रह्मणि परमात्मा देवता देवी गायत्री छन्दः प्राणायामे ओम नमो भगवते वासुदेवाय आत्मज्योतिरसंप्रदां ब्रह्मभूर्भुवः ओम मृत्युमन्त्रस्य मेरो प्रसर्गे सकलं गन्धः पूर्णमो देवता आसनोदये आधारशक्तये नमः पूर्णमासनाय नमः कमलासनाय सर्वेश्वरार्थे गन्धाक्षतपुष्पाणि तत्त्वया सदालोका देवीत्रं नश्वराजता संसहारयामि पवित्राम् अवसरमङ्गदेवता ये भूता विसंगता ये भूता वदनकरकारस्तेन अवस्रावन्तभूतानि विधातात् सर्वतो दिशां सर्वेषां विरोधेन पूजा सर्वसमानभेदं प्राच्यै ॐ भवाच्यै नमः ॐ प्रदीच्यै नमः ॐ मुलीच्यै नमः ॐ अन्तरिक्षाय नमः ॐ कर्मभूम्यै नमः देवतानामधिपतये ऋषिकाः कवर्णिनः देवामुदाहनयो जनेव धन्वानि तन्वस्ये ईक्षणां समः कायं कलवान्तारः भवान्